प्रिय मित्रों नमस्कार। आज के इस वीडियो में हम भगवान गणेश जी का आधि व्याधि हर गणेश जी का मयूरेश स्तोत्र बताने जा रहे हैं। आइए पाठ शुरू करते हैं। ब्रह्मोवाच पुराण पुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहं। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहं। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहं। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहं। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहं। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहं। मयूरेश उवाच इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहं। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहं। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहं। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहं। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहं। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहं। मयूरेश उवाच इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहं। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहं। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं। नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहम्। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम्। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहम्। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहम्। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच। पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहम्। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहम्। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहम्। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहम्। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम्। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहम्। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहम्। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच। पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहम्। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहम्। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहम्। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहम्। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम्। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहम्। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं। मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच। पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहम्। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहम्। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहम्। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहम्। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम्। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहम्। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहम्। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच। पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहम्। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहम्। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहम्। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहम्। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम्। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहम्। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहम्। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच। पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहम्। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहम्। सृजन्तं पालयन्तं च संहरन्तं निजेक्षया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहम्। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहम्। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहं। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहं। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहं। मयूरेश उवाच इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहं। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहं। सृजन्तं पालयन्तं च संहरन्तं निजेक्षया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहम्। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहं। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहं। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहं। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहं। मयूरेश उवाच इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहं। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहं। सृजन्तं पालयन्तं च संहरन्तं निजेक्षया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहं। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहं। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहं। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहं। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभं। ब्रह्मोवाच। पुराणपुरुषं देवं नानाक्रीडाकरं मुदा मायाविनं दुर्विभाग्यं मयूरेशं नमाम्यहं। परात्परं चिदानन्दं निर्विकारं हृदि स्थितं गुणातीतं गुणमयं मयूरेशं नमाम्यहं। सृजन्तं पालयन्तं च संहरन्तं निजेच्छया सर्वविघ्नहरं देवं मयूरेशं नमाम्यहं। नानादैत्यनिहन्तारं नानारूपाणि बिभ्रतं नानायुधधरं भक्त्या मयूरेशं नमाम्यहं। इन्द्रादिदेवतावृन्दैरभीष्टतामहर्निशं सदसद्व्यक्तमव्यक्तं मयूरेशं नमाम्यहं। सर्वशक्तिमयं देवं सर्वरूपधरं विभुं सर्वविद्याप्रवक्तारं मयूरेशं नमाम्यहं। पार्वतीनन्दनं शम्भो रानन्दपरिवर्धनं भक्तानन्दकरं नित्यं मयूरेशं नमाम्यहं। मुनिध्येयं मुनिनुतं मुनिकामप्रपूरकं समष्टिव्यष्टिरूपं त्वां मयूरेशं नमाम्यहं। सर्वज्ञाननिहन्तारं सर्वज्ञानकरं शुचिं सत्यज्ञानमयं सत्यं मयूरेशं नमाम्यहम्। अनेककोटिब्रह्माण्ड नायकं जगदीश्वरम् अनन्तविभवं विष्णुं मयूरेशं नमाम्यहम्। मयूरेश उवाच। इदं ब्रह्मकरं स्तोत्रं सर्वपापप्रणाशनं कारागृहगतानां च मोचनं दिनसप्तकात् आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभम्। आधिव्याधिहरं चैव भुक्तिमुक्तिप्रदं शुभम्। मयूरेश स्तोत्रं संपूर्णम्। प्रिय दर्शकों, गणेश जी का यह स्तोत्र सभी प्रकार की आधि व्याधि को दूर करने वाला है। आप बुधवार के दिन इस स्तोत्र के 11 पाठ श्रवण करें, आपको लाभ अवश्य प्राप्त होगा। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं एक और वीडियो में। हर हर महादेव।